ॐ श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहृदिबन्तोष्टूयमानो व्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तदशे पाठे आदौ तावत् तत्र मुण्डमिश्रश्लक्षणेत्यादिसूत्रे प्रातिपदिकाद्धात्वर्थे इत्येव सिद्धे केषाञ्चित् ग्रहणं सापेक्षेभ्यो वणिजर्थम् इति योऽयं सिद्धान्तः विगतपाठे आरब्धः तस्य उदाहरणत्वेन मुण्डयति माणवकं मिश्रयति अन्नं श्लक्षणयति वस्त्रं लवणयति व्यञ्जनम् इत्यादीनि उदाहरणानि साधितानि। ततः प्रकृतसूत्रे हरिकल्योः अदन्तत्वार्थं पाठः कृतः वर्तते इत्युक्तम्। ततः सत्यापपाश इति सूत्रस्य विषये अग्रे चर्चा आरब्धा। तत्र सत्यस्य आपुगर्थम् इत्युक्तम्। नाम तस्मिन् सूत्रे सत्यापपाश इत्यादि सूत्रे सत्यशब्दस्य पाठः आपुगागमार्थं कृतः वर्तते इति उक्तं। केषाञ्चित्तु प्रपञ्चार्थम् इत्युक्तं। ततः कानिचन उदाहरणानि क्रमशः अस्माभिः दृष्टानि। यथा सत्यं करोति आचष्टे वा सत्यापयति। अर्थवेदयोः अपि आपुग् वक्तव्यः। एवम् अर्थवेदयोरप्यापुग् वक्तव्यः एवमेवम् इति वार्तिकं पठितम्। अर्थापयति वेदापयति इति उदाहरणद्वयं साधितं। ततः सत्यापपाश इति सूत्रे पाशशब्दमादाय उदाहरणं दृष्टं। पाशं विमुञ्चति विपाशयति, रूपं पश्यति रूपयति इति साधितं। ततः वीणया उपगायति इति उपवीणयति इति उदाहरणं साधितं। नाम वीणाशब्दः अग्रिमः सूत्रे आसीत् इति कृत्वा समीचीनं। ततः एवं मूले एतावान् विशेषः पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। हरिकल्योरिति एवं च ताभ्यां सापेक्षाभ्यां णिच् तद्ग्रहणस्य अदन्तत्वनिपातनेन चरितार्थत्वादिति भावः। ननु सत्यशब्दात् तत्करोति इत्यादिनैव णिच् सिद्धेः सत्याप इति सूत्रे सत्यग्रहणं व्यर्थम् इत्यतः सत्यस्यापुगर्थम् इति केषाञ्चिदिति पाशादीनामित्यर्थः। सत्यापयतीति आपुग्विधिसामर्थ्यान्नटिलोपः पाशं विमुञ्चति इत्यादौ प्रातिपदिकाद्धात्वर्थे इति णिच् इति एतावांश्च भागः अस्माभिः व्याख्यायां गते पाठे पठितः। अयम् अस्मत्क्रमे तिङन्ते नामधातुप्रकरणस्य सप्तदशपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे तिङन्ते नामधातुप्रकरणस्य अष्टादशः पाठः तत्र आरब्धो भवति। तत्र मूले अग्रे उच्यते तूलेन अनुकुष्णाति अनुतूलयति एवमस्ति। कथयति तृणाग्रं तूलेन अनुघट्टयति इत्यर्थः। तृणाग्रभागः यः अस्ति तत् तूलमाध्यमेन नाम तूलद्वारा अनुघट्टयति नाम निष्कासयति इति भावः। तूलेन अनुकुष्णाति। कुशधातुः प्रायः कुशधातुः अत्र स्वीकृतः यः श्नाविकरणः एवं खलु। अतः अनुतूलयति इति अत्र
क्रियापदं प्रदत्तं वर्तते। अस्य अनु उपसर्गपूर्वकत्वात् तूल इति धातोः णिचि सति अनुतूलि इति ण्यन्तः धातुः सिद्धो भवति। अस्य रूपाणि वदामः। तत्रादौ लटि, तत्रापि परस्मैपदपक्षे अनुतूलयति, अनुतूलयतः, अनुतूलयन्ति, अनुतूलयसि, अनुतूलयत्थः, अनुतूलयथ, अनुतूलयामि, अनुतूलयावः, अनुतूलयामः। आत्मनेपदपक्षे अनुतूलयते, अनुतूलयेते, अनुतूलयन्ते, अनुतूलयसे, अनुतूलयेथे, अनुतूलयध्वे, अनुतूलये, अनुतूलयावहे, अनुतूलयामहे। ततः लिटि परस्मैपदपक्षे अनुतूलयाञ्चकार, अनुतूलयाञ्चक्रतुः, अनुतूलयाञ्चक्रुः, अनुतूलयाञ्चकर्थ, अनुतूलयाञ्चक्रतुः, अनुतूलयाञ्चक्र, अनुतूलयाञ्चकार, अनुतूलयाञ्चक्र, अनुतूलयाञ्चकृव, अनुतूलयाञ्चकृम। ततः आत्मने नैव भुविलिटि अनुतूलयां बभूव, अनुतूलयां बभूवतुः, अनुतूलयां बभूवुः, अनुतूलयां बभूविथ, अनुतूलयां बभूवथुः, अनुतूलयां बभूव, अनुतूलयां बभूव, अनुतूलयां बभूविव, अनुतूलयां बभूविम। असिलिटि अनुतूलयामास, अनुतूलयामासतुः, अनुतूलयामासुः, अनुतूलयामासिथ, अनुतूलयामासथुः, अनुतूलयामास, अनुतूलयामास, अनुतूलयामासिव, अनुतूलयामासिम। ततः अग्रे लुटि परस्मैपदपक्षे अनुतूलयिता, अनुतूलयितारौ, अनुतूलयितारः, अनुतूलयितासि, अनुतूलयितास्थः, अनुतूलयितास्थ, अनुतूलयितास्मि, अनुतूलयितास्वः, अनुतूलयितास्मः। आत्मनेपदपक्षे अनुतूलयिता, अनुतूलयितारौ, अनुतूलयितारः, अनुतूलयितासे, अनुतूलयितासाथे, अनुतूलयिताध्वे, अनुतूलयिताहे, अनुतूलयितास्वहे, अनुतूलयितास्महे। ततः लृटि अनुतूलयिष्यति, अनुतूलयिष्यतः, अनुतूलयिष्यन्ति, अनुतूलयिष्यसि, अनुतूलयिष्यथः, अनुतूलयिष्यथ, अनुतूलयिष्यामि, अनुतूलयिष्यावः, अनुतूलयिष्यामः। आत्मनेपदपक्षे अनुतूलयिष्यते, अनुतूलयिष्येते, अनुतूलयिष्यन्ते, अनुतूलयिष्यसे, अनुतूलयिष्येथे, अनुतूलयिष्यध्वे, अनुतूलयिष्ये, अनुतूलयिष्यावहे, अनुतूलयिष्यामहे। ततः लोटि परस्मैपदपक्षे अनुतूलयतु, अनुतूलयतात्, अनुतूलयतम्, अनुतूलयताम्, अनुतूलयन्तु, अनुतूलय, अनुतूलयतात्, अनुतूलयतम्, अनुतूलयत, अनुतूलयानि, अनुतूलयाव, अनुतूलयाम। आत्मनेपदपक्षे अनुतूलयताम्, अनुतूलयेताम्, अनुतूलयन्ताम्, अनुतूलयस्व, अनुतूलयेथाम्, अनुतूलयध्वम्, अनुतूलयै, अनुतूलयावहै, अनुतूलयामहै। लङि परस्मैपदपक्षे अन्वतूलयत्, अन्वतूलयताम्, अन्वतूलयन्, अन्वतूलयः, अन्वतूलयतम्, अन्वतूलयत, अन्वतूलयम्, अन्वतूलयाव, अन्वतूलयाम। आत्मनेपदपक्षे अन्वतूलयत, अन्वतूलयेताम्, अन्वतूलयन्त, अन्वतूलयथाः, अन्वतूलयेथाम्, अन्वतूलयध्वम्, अन्वतूलये, अन्वतूलयावहि, अन्वतूलयामहि। विधिलिङि परस्मैपदपक्षे अनुतूलयेत्, अनुतूलयेताम्, अनुतूलयेयुः, अनुतूलयेः, अनुतूलयेतम्, अनुतूलयेत, अनुतूलयेयम्, अनुतूलयेव, अनुतूलयेम। आत्मनेपदपक्षे अनुतूलयेत, अनुतूलयेयाताम्, अनुतूलयेरन्, अनुतूलयेथाः, अनुतूलयेयाथाम्, अनुतूलयेध्वम्, अनुतूलयेय, अनुतूलयेवहि, अनुतूलयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे अनुतूल्यात्, अनुतूल्यास्ताम्, अनुतूल्यासुः, अनुतूल्याः, अनुतूल्यास्तम्, अनुतूल्यास्त, अनुतूल्यासम्, अनुतूल्यास्व, अनुतूल्यास्म। आत्मनेपदपक्षे अनुतूलयिषीष्ट, अनुतूलयिषीयास्ताम्, अनुतूलयिषीरन्, अनुतूलयिषीष्ठाः, अनुतूलयिषीयास्थाम्, अनुतूलयिषीढ्वम्, अनुतूलयिषीय, अनुतूलयिषीवहि, अनुतूलयिषीमहि। ततः अग्रे तत्र लुङि परस्मैपदपक्षे अन्वतुतूलत्, अन्वतुतूलताम्, अन्वतुतूलन्, अन्वतुतूलः, अन्वतुतूलतम्, अन्वतुतूलत, अन्वतुतूलम्, अन्वतुतूलाव, अन्वतुतूलाम। आत्मनेपदपक्षे अन्वतुतूलत, अन्वतुतूलेताम्, अन्वतुतूलन्त, अन्वतुतूलथाः, अन्वतुतूलेथाम्, अन्वतुतूलध्वम्, अन्वतुतूले, अन्वतुतूलावहि, अन्वतुतूलामहि।
लृङि परस्मैपदपक्षे अन्वतूलयिष्यत् अन्वतूलयिष्येताम् अन्वतूलयिष्यन् अन्वतूलयिष्यत् अन्वतूलयिष्यताम् अन्वतूलयिष्यन् अन्वतूलयिष्यः अन्वतूलयिष्यतम् अन्वतूलयिष्यत अन्वतूलयिष्यम् अन्वतूलयिष्याव अन्वतूलयिष्याम। समीचीनम्। आत्मनेपदपक्षे अन्वतूलयिष्यत अन्वतूलयिष्येताम् अन्वतूलयिष्यन्त अन्वतूलयिष्यथाः अन्वतूलयिष्येथाम् अन्वतूलयिष्यध्वम् अन्वतूलयिष्ये अन्वतूलयिष्यावहि अन्वतूलयिष्यामहि। समीचीनम्। सत्यावपाशरूपवीणातूलश्लोक अग्रिमः श्लोक इति शब्दः वर्तते। तत्र कथयति मूले श्लोकैः उपस्तौति उपश्लोकयति इति। श्लोकानां माध्यमेन स्तुतिं करोति इति भावः। उपश्लोकी इति ण्यन्तः धातुः भवति अस्य लटि परस्मैपदपक्षे। उपश्लोकयति उपश्लोकयतः उपश्लोकयन्ति उपश्लोकयसि उपश्लोकयथः उपश्लोकयथ उपश्लोकयामि उपश्लोकयावः उपश्लोकयामः। समीचीनम्। आत्मनेपदपक्षे उपश्लोकयते उपश्लोकयेते उपश्लोकयन्ते उपश्लोकयसे उपश्लोकयेथे उपश्लोकयध्वे उपश्लोकये उपश्लोकयावहे उपश्लोकयामहे। लिटि परस्मैपदपक्षे उपश्लोकयाञ्चकार उपश्लोकयाञ्चक्रतुः उपश्लोकयाञ्चक्रुः उपश्लोकयाञ्चकर्थ उपश्लोकयाञ्चक्रतुः उपश्लोकयाञ्चक्र उपश्लोकयाञ्चकार उपश्लोकयाञ्चक्र उपश्लोकयाञ्चकृव उपश्लोकयाञ्चकृम। ततः भुविलिटि उपश्लोकयां बभूव उपश्लोकयां बभूवतुः उपश्लोकयां बभूवुः उपश्लोकयां बभूविथ उपश्लोकयां बभूवथुः उपश्लोकयां बभूव उपश्लोकयां बभूव उपश्लोकयां बभूविव उपश्लोकयां बभूविम। असिडिटि उपश्लोकयामास उपश्लोकयामासतुः उपश्लोकयामासुः उपश्लोकयामासिथ उपश्लोकयामासतुः उपश्लोकयामास उपश्लोकयामास उपश्लोकयामासिव उपश्लोकयामासिम। लुटि उपश्लोकयिता उपश्लोकयितारु उपश्लोकयितारः उपश्लोकयितासि उपश्लोकयितास्थः उपश्लोकयितास्थ उपश्लोकयितास्मि उपश्लोकयितास्वः उपश्लोकयितास्मः। आत्मनेपदपक्षे उपश्लोकयिता उपश्लोकयितारु उपश्लोकयितारः उपश्लोकयितासे उपश्लोकयितासाथे उपश्लोकयिताध्वे उपश्लोकयिताहे उपश्लोकयितास्वहे उपश्लोकयितास्महे। ततः लृटि परस्मैपदपक्षे उपश्लोकयिष्यति उपश्लोकयिष्यतः उपश्लोकयिष्यन्ति उपश्लोकयिष्यसि उपश्लोकयिष्यथः उपश्लोकयिष्यथ उपश्लोकयिष्यामि उपश्लोकयिष्यावः उपश्लोकयिष्यामः। आत्मनेपदपक्षे उपश्लोकयिष्यते उपश्लोकयिष्येते उपश्लोकयिष्यन्ते उपश्लोकयिष्यसे उपश्लोकयिष्येथे उपश्लोकयिष्यध्वे उपश्लोकयिष्ये उपश्लोकयिष्यावहे उपश्लोकयिष्यामहे। ततः लोटि परस्मैपदपक्षे उपश्लोकयतु उपश्लोकयतात् उपश्लोकयताम् उपश्लोकयन्तु उपश्लोकय उपश्लोकयतात् उपश्लोकयतम् उपश्लोकयत उपश्लोकयानि उपश्लोकयाव उपश्लोकयाम। आत्मनेपदपक्षे उपश्लोकयताम् उपश्लोकयेताम् उपश्लोकयन्ताम् उपश्लोकयस्व उपश्लोकयेथाम् उपश्लोकयध्वम् उपश्लोकये उपश्लोकयै उपश्लोकयावहै उपश्लोकयामहि। समीचीनं। ततः विधिलिङि परस्मैपदपक्षे अनैव लङि परस्मैपदपक्षे उपाश्लोकयत् उपाश्लोकयताम् उपाश्लोकयन् उपाश्लोकयः उपाश्लोकयतम् उपाश्लोकयत उपाश्लोकयम् उपाश्लोकयाव उपाश्लोकयाम। आत्मनेपदपक्षे उपाश्लोकयत उपाश्लोकयेताम् उपाश्लोकयन्त उपाश्लोकयथाः उपाश्लोकयेथाम् उपाश्लोकयध्वम् उपाश्लोकये उपाश्लोकयावहि उपाश्लोकयामहि। विधिलिङि परस्मैपदपक्षे उपश्लोकयेत् उपश्लोकयेताम् उपश्लोकयेयुः उपश्लोकयेः उपश्लोकयेतम् उपश्लोकयेत
उपश्लोकयेयम् उपश्लोकयेव उपश्लोकयेम आत्मनेपदपक्षे उपश्लोकयेत उपश्लोकयेयाताम् उपश्लोकयेरन् उपश्लोकयेथाः उपश्लोकयेयाथाम् उपश्लोकयेध्वम् उपश्लोकयेय उपश्लोकयेवहि उपश्लोकयेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे उपश्लोक्यात् उपश्लोक्यास्ताम् उपश्लोक्यासुः उपश्लोक्याः उपश्लोक्यास्तम् उपश्लोक्यास्ता उपश्लोक्यासम् उपश्लोक्यास्व उपश्लोक्यास्म आत्मनेपदपक्षे उपश्लोकयिषीष्ट उपश्लोकयिषीयास्ताम् उपश्लोकयिषीरन् उपश्लोकयिषीष्ठाः उपश्लोकयिषीयास्थाम् उपश्लोकयिषीढ्वम् उपश्लोकयिषीय उपश्लोकयिषीवहि उपश्लोकयिषीमहि। ततः लुङि परस्मैपदपक्षे उपाशुश्लोकत् उपाशुश्लोकताम् उपाशुश्लोकता उपाशुश्लोकथाः उपाशुश्लोकथाम् उपाशुश्लोकतम् उपाशुश्लोकता एवम् उपाशुश्लोकं मध्यमपुरुषे पुनः वदामि उपाशुश्लोकः उपाशुश्लोकतम् उपाशुश्लोकता उपाशुश्लोकम् उपाशुश्लोकाव उपाशुश्लोकाम आत्मनेपदपक्षे उपाशुश्लोकता उपाशुश्लोकेताम् उपाशुश्लोकन्त उपाशुश्लोकथाः उपाशुश्लोकेथाम् उपाशुश्लोकध्वम् उपाशुश्लोके उपाशुश्लोकावहि उपाशुश्लोकामहि। समीचीनं। ततः लृङि परस्मैपदपक्षे उपाश्लोकयिष्यत् उपाश्लोकयिष्येताम् उपाश्लोकयिष्यन्त उपाश्लोकयिष्यन् पुनः वदामि उपाश्लोकयिष्यत् उपाश्लोकयिष्यताम् उपाश्लोकयिष्यन् उपाश्लोकयिष्यः उपाश्लोकयिष्यतम् उपाश्लोकयिष्यत उपाश्लोकयिष्यम् उपाश्लोकयिष्याव उपाश्लोकयिष्याम आत्मनेपदपक्षे उपाश्लोकयिष्यत उपाश्लोकयिष्येताम् उपाश्लोकयिष्यन्त उपाश्लोकयिष्यथाः उपाश्लोकयिष्येथाम् उपाश्लोकयिष्यध्वम् उपाश्लोकयिष्ये उपाश्लोकयिष्यावहि उपाश्लोकयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे सत्यापपाशरूपवीणातूलश्लोकसेना लोमत्वच लोम सेना श्लोकानन्तरं सेना इति शब्दः अस्ति खलु तद्विषये कथयति। सेनया अभियाति अभिषेणयति एवं खलु सेनया अभियाति नाम सेनया सह आगच्छति इति भावः एवं खलु। अतः अत्र णेजन्तः अभिषेणि नाम षत्वं भवति तत्र षत्वं समारयति उपसर्गात् सुनोति इति शः एतेन षत्वं भवति। अतः तत्र अभ्यषेणयत् इति लङि अपि एकं रूपं प्रदत्तवान् अस्ति मूले लटि तु दत्तमेव अभिषेणयति इति सम्यक् रूपं वदामः। तत्र लटि परस्मैपदपक्षे अभिषेणयति अभिषेणयतः अभिषेणयन्ति अभिषेणयसि अभिषेणयथः अभिषेणयथ अभिषेणयामि अभिषेणयावः अभिषेणयामः आत्मनेपदपक्षे अभिषेणयते अभिषेणयेते अभिषेणयन्ते अभिषेणयसे अभिषेणयेथे अभिषेणयध्वे अभिषेणये अभिषेणयावहे अभिषेणयामहे लिटि परस्मैपदपक्षे अभिषेणयाञ्चकार अभिषेणयाञ्चक्रतुः अभिषेणयाञ्चक्रुः अभिषेणयाञ्चकर्थ अभिषेणयाञ्चक्रतुः अभिषेणयाञ्चक्र अभिषेणयाञ्चकार अभिषेणयाञ्चकर अभिषेणयाञ्चकृप अभिषेणयाञ्चकृम भूलिटि अभिषेणयां बभूव अभिषेणयां बभूवतुः अभिषेणयां बभूवुः अभिषेणयां बभूविथ अभिषेणयां बभूवथुः अभिषेणयां बभूव अभिषेणयां बभूव अभिषेणयां बभूविव अभिषेणयां बभूविम असिलिटि अभिषेणयामास अभिषेणयामासतुः अभिषेणयामासुः अभिषेणयामासिथ अभिषेणयामासतुः अभिषेणयामास अभिषेणयामास अभिषेणयामासिव अभिषेणयामासिम क्रीडिटि अभिषेणयाञ्चक्रे अभिषेणयाञ्चक्राते अभिषेणयाञ्चक्रिरे अभिषेणयाञ्चक्रिषे अभिषेणयाञ्चक्राथे अभिषेणयाञ्चक्रिड्ढे
अभिषेणयान् चक्रे अभिषेणयान् चक्रिमहे अभिषेणयान् चक्रिमहे। ततः लुटि परस्मैपदपक्षे अभिषेणयिता अभिषेणयितारौ अभिषेणयितारः अभिषेणयितासि अभिषेणयितास्थः अभिषेणयितास्थ अभिषेणयितास्मि अभिषेणयितास्वः अभिषेणयितास्मः। आत्मनेपदपक्षे अभिषेणयिता अभिषेणयितारौ अभिषेणयितारः अभिषेणयितासे अभिषेणयितासाथे अभिषेणयिताध्वे अभिषेणयिताहे अभिषेणयितास्वहे अभिषेणयितास्महे। लृटि परस्मैपदपक्षे अभिषेणयिष्यति अभिषेणयिष्यतः अभिषेणयिष्यन्ति अभिषेणयिष्यसि अभिषेणयिष्यथः अभिषेणयिष्यथ अभिषेणयिष्यामि अभिषेणयिष्यावः अभिषेणयिष्यामः। आत्मनेपदपक्षे अभिषेणयिष्यते अभिषेणयिष्येते अभिषेणयिष्यन्ते अभिषेणयिष्यसे अभिषेणयिष्येथे अभिषेणयिष्यध्वे अभिषेणयिष्ये अभिषेणयिष्यावहे अभिषेणयिष्यामहे। लोटि परस्मैपदपक्षे अभिषेणयतु अभिषेणयतात् अभिषेणयताम् अभिषेणयन्तु अभिषेणय अभिषेणयतात् अभिषेणयतम् अभिषेणयत अभिषेणयानि अभिषेणयाव अभिषेणयाम। आत्मनेपदपक्षे अभिषेणयताम् अभिषेणयेताम् अभिषेणयन्ताम् अभिषेणयस्व अभिषेणयेथाम् अभिषेणयध्वम् अभिषेणयै अभिषेणयावहै अभिषेणयामहै इति भवति। अग्रे प्राक्सितादितिषः इति उक्तवान् खलु, क्व अभ्यषेणयत् इति। ननः अडागमेन व्यवधाने सत्यपि प्राक्सितादड्व्यवायेऽपि तेन षत्वं भवति। सम्यक् रूपाणि वदामः। तत्र परस्मैपदपक्षे आदौ वदामः। अभ्यषेणयत् अभ्यषेणयताम् अभ्यषेणयन् अभ्यषेणयः अभ्यषेणयतम् अभ्यषेणयत अभ्यषेणयम् अभ्यषेणयाव अभ्यषेणयाम। आत्मनेपदपक्षे अभ्यषेणयता अभ्यषेणयेताम् अभ्यषेणयन्त अभ्यषेणयथाः अभ्यषेणयेथाम् अभ्यषेणयध्वम् अभ्यषेणये अभ्यषेणयावहि अभ्यषेणयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे अभिषेणयेत् अभिषेणयेताम् अभिषेणयेयुः अभिषेणयेः अभिषेणयेतम् अभिषेणयेत अभिषेणयेः अभिषेणयेतम् अभिषेणयेत। मध्यम उत्तमपुरुष अभिषेणयेयम् अभिषेणयेव अभिषेणयेम। आत्मनेपदपक्षे अभिषेणयेता अभिषेणयेयाताम् अभिषेणयेरन् अभिषेणयेः अभिषेणयेतम् अभिषेणयेत अभिषेणयेयम् अभिषेणयेव अभिषेणयेम। आशीलिङ्गि परस्मैपदपक्षे अभिषेण्यात् अभिषेण्यास्ताम् अभिषेण्यासुः अभिषेण्याः अभिषेण्यास्तम् अभिषेण्यास्त अभिषेण्यासम् अभिषेण्यास्व अभिषेण्यास्म। आत्मनेपदपक्षे अभिषेणयिषीष्ट अभिषेणयिषीयास्ताम् अभिषेणयिषीरन् अभिषेणयिषीष्ठाः अभिषेणयिषीयास्थाम् अभिषेणयिषीढ्वम् अभिषेणयिषीय अभिषेणयिषीवहि अभिषेणयिषीमहि। ततः अग्रे लुङि परस्मैपदपक्षे अभ्यशिषेणत् अभ्यशिषेणत नैव अभ्यशिषेणत् अभ्यशिषेणताम् अभ्यशिषेणन् अभ्यशिषेणः अभ्यशिषेणतम् अभ्यशिषेणत अभ्यशिषेणम् अभ्यशिषेणाव अभ्यशिषेणाम। आत्मनेपदपक्षे अभ्यशिषेणत अभ्यशिषेणेताम् अभ्यशिषेणन्त अभ्यशिषेणथाः अभ्यशिषेणेथाम् अभ्यशिषेणध्वम् अभ्यशिषेणे अभ्यशिषेणावहि अभ्यशिषेणामहि। लृङि परस्मैपदपक्षे अभ्यषेणयिष्यत् अभ्यषेणयिष्यताम् अभ्यषेणयिष्यन् अभ्यषेणयिष्यः अभ्यषेणयिष्यतम् अभ्यषेणयिष्यत अभ्यषेणयिष्यम् अभ्यषेणयिष्याव अभ्यषेणयिष्याम। आत्मनेपदपक्षे अभ्यषेणयिष्यत अभ्यषेणयिष्येताम् अभ्यषेणयिष्यन्त अभ्यषेणयिष्यः अभ्यषेणयिष्येथाम् अभ्यषेणयिष्यध्वम् अभ्यषेणयिष्ये अभ्यषेणयिष्यावहि अभ्यषेणयिष्यामहि।
इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे उच्यते अभिशिषेण येषति। पश्यन्तु व्याख्याते अभिषेणि इति इति अण्यन्तात् सनि रूपम्, अण्यन्तात् सन्नन्तमिदं वर्तते। तत्र कथयति मूले किं स्थादिष्वभ्यासेन चाभ्यासस्य इति षः एतेन अत्र अभ्यासस्य अनभ्यासस्य वा षत्वं भवति। अत्र अभिशिषेण येष इति अण्यन्तात् सन्नन्तः धातुः सिद्धः भवति। समीचीनं। सादिष्वाभ्यासेन चाभ्याससिद्धेन षत्वं भवति उभयत्रापि। सूत्रमिदं पूर्वं पठितमस्ति अस्माभिः। अतः रूपाणि तत्र वदामः। पूर्ववत्सनः इति पुरस्कृत्य तत्र पूर्ववत्सनः नाम प्रकृते अण्यन्तात् विहितः। अण्यन्तश्च यः धातुः सः तु उभयपदी खलु, अतः सन्नन्तस्यापि अत्र उभयपदित्वं स्यात् खलु इति अहं चिन्तयामि। अस्तु, वदामः, रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे अभिशिषेण यति, अभिशिषेण यतः, अभिशिषेण यन्ति, अभिशिषेण यसि, अभिशिषेण यत्थः, अभिशिषेण यथ, अभिशिषेण नैव, तत्र मूले किं रूपं दत्तम्, अभिशिषेण येषति इति भवति खलु, अभिशिषेण येषति। अतः अभिशिषेण येषति, अभिशिषेण येषतः, अभिशिषेण येषन्ति, अभिशिषेण येषसि, अभिशिषेण येषथः, अभिशिषेण येषथः, अभिशिषेण येषामि, अभिशिषेण येषावः, अभिशिषेण येषामः। एवं रूपाणि भवन्ति। आत्मनेपदपक्षे अभिशिषेण येषते, अभिशिषेण येषेते, अभिशिषेण येषन्ते, अभिशिषेण येषसे, अभिशिषेण येषेथे, अभिशिषेण येषद्भे, अभिशिषेण येषे, अभिशिषेण येषावहे, अभिशिषेण येषामहे। एवं खलु। तत्र लिट् लकारः भवति। लिटि परस्मैपदपक्षे अभिशिषेण येषां चकार, अभिशिषेण येषां चक्रतुः, अभिशिषेण येषां चक्रुः, अभिशिषेण येषां चकर्थ, अभिशिषेण येषां चक्रथुः, अभिशिषेण येषां चक्र, अभिशिषेण येषां चकार, अभिशिषेण येषां चकर, अभिशिषेण येषां चकर, अभिशिषेण येषां चकृव, अभिशिषेण येषां चकृम। समीचीनं। भुविलिटि अभिशिषेण येषां बभूव, अभिशिषेण येषां बभूवतुः, अभिशिषेण येषां बभूवुः, अभिशिषेण येषां बभूविथ, अभिशिषेण येषां बभूवथुः, अभिशिषेण येषां बभूव, अभिशिषेण येषां बभूव, अभिशिषेण येषां बभूविव, अभिशिषेण येषां बभूविम। असिलिटि अभिशिषेण येषामास, अभिशिषेण येषामासतुः, अभिशिषेण येषामासुः, अभिशिषेण येषामासिथ, अभिशिषेण येषामासतुः, अभिशिषेण येषामास, अभिशिषेण येषामास, अभिशिषेण येषामासिव, अभिशिषेण येषामासिम। ततः अग्रे आत्मनेपदपक्षे वदामः। अभिशिषेण येषां चक्रे, अभिशिषेण येषां चक्राते, अभिशिषेण येषां चक्रिरे, अभिशिषेण येषां चक्रिषे, अभिशिषेण येषां चक्राथे, अभिशिषेण येषां चक्रिड्वे, अभिशिषेण येषां चक्रे, अभिशिषेण येषां चक्रुवहे, अभिशिषेण येषां चक्रिमहे। समीचीनम्। इदानीं लुटि तत्र परस्मैपदपक्षे आदौ वदामः अभिशिषेण येषिता। एवं खलु। अभिशिषेण येषिता, अभिशिषेण येषितारौ, अभिशिषेण येषितारः, अभिशिषेण येषितासि, अभिशिषेण येषितास्थः, अभिशिषेण येषितास्थ, अभिशिषेण येषितास्मि, अभिशिषेण येषितास्वः, अभिशिषेण येषितास्मः। आत्मनेपदपक्षे
अभिशेषेण ईशिता अभिशेषेण ईशितारौ अभिशेषेण ईशितारः अभिशेषेण ईशितासे अभिशेषेण ईशितासाथे अभिशेषेण ईशिताध्वे अभिशेषेण ईशिताहे अभिशेषेण ईशितास्वहे अभिशेषेण ईशितास्महे। ततः लृटि परस्मैपदपक्षे अभिशेषेण ईशिष्यति अभिशेषेण ईशिष्यतः अभिशेषेण ईशिष्यन्ति अभिशेषेण ईशिष्यसि अभिशेषेण ईशिष्यथः अभिशेषेण ईशिष्यथ अभिशेषेण ईशिष्यामि अभिशेषेण ईशिष्यावः अभिशेषेण ईशिष्यामः। समीचीनम्। ततः आत्मनेपदपक्षे अभिशेषेण ईशिष्यते अभिशेषेण ईशिष्येते अभिशेषेण ईशिष्यन्ते अभिशेषेण ईशिष्यसे अभिशेषेण ईशिष्येथे अभिशेषेण ईशिष्यध्वे अभिशेषेण ईशिष्ये अभिशेषेण ईशिष्यावहे अभिशेषेण ईशिष्यामहे। समीचीनं। लोटि तत्रापि परस्मैपदपक्षे आदौ वदामः अभिशेषेण ईषतु अभिशेषेण ईषत्तात् अभिशेषेण ईषताम् अभिशेषेण ईषन्तु अभिशेषेण ईष अभिशेषेण ईषतात् अभिशेषेण ईषतम् अभिशेषेण ईषत अभिशेषेण ईशाणि अभिशेषेण ईशाव अभिशेषेण ईशाम। सम्यक्। ततः तत्र लुङ्लक् क्षन्तव्यः आत्मनेपदपक्षे लुटि आत्मनेपदपक्षे लोटि अधुना वदामः अभिशेषेण ईषताम् अभिशेषेण ईशयताम् अभिशेषेण ईषन्ताम् अभिशेषेण ईषस्व अभिशेषेण ईशयथाम् अभिशेषेण ईषध्वम् अभिशेषेण ईशै अभिशेषेण ईशावहै अभिशेषेण ईशामहै। इदानीम् अग्रे लुटः अनन्तरं लङ्लकारः भवति तस्य परस्मैपदपक्षे रूपाणि वदामः अभ्यशिषेण ईषत् अभ्यशिषेण ईषताम् अभ्यशिषेण ईषन् अभ्यशिषेण ईषः अभ्यशिषेण ईषत्तम् अभ्यशिषेण ईषत अभ्यशिषेण ईषम् अभ्यशिषेण ईशाव अभ्यशिषेण ईशाम। समीचीनम्। इति परस्मैपदपक्षे आत्मनेपदपक्षे अभ्यशिषेण ईषता अभ्यशिषेण ईशयताम् अभ्यशिषेण ईषन्त अभ्यशिषेण ईषथाः अभ्यशिषेण ईशयथाम् अभ्यशिषेण ईषध्वम् अभ्यशिषेण ईशै अभ्यशिषेण ईशे अभ्यशिषेण ईशावहि अभ्यशिषेण ईशामहि। समीचीनम्। अग्रे लङ्लकारः भवति क्षन्तव्य विधिलिङ्लकारः भवति तस्य परस्मैपदपक्षे वदामः रूपाणि अभिशिषेण ईषेत् अभिशिषेण ईशयताम् अभिशिषेण ईशेयुः अभिशिषेण ईशेः अभिशिषेण ईशयतम् अभिशिषेण ईशयत अभिशिषेण ईशेयम् अभिशिषेण ईशेव अभिशिषेण ईशेम। समीचीनम्। आत्मनेपदपक्षे अभिशिषेण ईशयता अभिशिषेण ईशेयाताम् अभिशिषेण ईशेरन् अभिशिषेण ईशेथाः अभिशिषेण ईशेयाथाम् अभिशिषेण ईशेध्वम् अभिशिषेण ईशेय अभिशिषेण ईशेवहि अभिशिषेण ईशेमहि। ततः आशीलिङ्गे परस्मैपदपक्षे अभिशिषेण ईष्यात् अभिशिषेण ईष्यास्ताम् अभिशिषेण ईष्यासुः अभिशिषेण ईष्याः अभिशिषेण ईष्यास्थाम् अभिशिषेण ईष्यास्ता अभिशिषेण ईष्यासम् अभिशिषेण ईष्यास्व अभिशिषेण ईष्यास्म। ततः आशीलिङ्लकारे अभिशिषेण ईशिष्ट नैव एवमेव खलु अभिशिषेण ईशीयास्ताम् अभिशिषेण ईशीरन् एवं खलु अभिशिषेण ईशीरन् अभिशिषेण ईशिष्ठाः
अविशेषेण ईशीयास्थाम् अविशेषेण ईशीढ्वम् अविशेषेण ईशीय अविशेषेण ईशीवहि अविशेषेण ईशीमहि। ततः लुङि परस्मैपदपक्षे अभ्यशिषेण यिषीत् अभ्यशिषेण यिषिष्टाम् अभ्यशिषेण यिषिषुः अभ्यशिषेण यिषीः अभ्यशिषेण यिषिष्टम् अभ्यशिषेण यिषिष्टा अभ्यशिषेण यिषिषम् अभ्यशिषेण यिषिष्व अभ्यशिषेण यिषिष्म। आत्मनेपदपक्षे अभ्यशिषेण यिषिष्टा अभ्यशिषेण यिषिषाताम् अभ्यशिषेण यिषिषत अभ्यशिषेण यिषिष्ठाः अभ्यशिषेण यिषिषाथाम् अभ्यशिषेण यिषीढ्वम् अभ्यशिषेण यिषिषि अभ्यशिषेण यिषिष्वहि अभ्यशिषेण यिषिष्महि। सम्यक्। लृङि परस्मैपदपक्षे अभ्यशिषेण यिषिष्यत् अभ्यशिषेण यिषिष्यताम् अभ्यशिषेण यिषिष्यन् अभ्यशिषेण यिषिष्यः अभ्यशिषेण यिषिष्यतम् अभ्यशिषेण यिषिष्यत अभ्यशिषेण यिषिष्यम् अभ्यशिषेण यिषिष्याव अभ्यशिषेण यिषिष्याम। सम्यक्। इति इमानि अत्र रूपाणि भवन्ति। मध्ये प्रसङ्गवशात् सन्नन्तम् आगतं, यद्यपि सञ्चर्चा अत्रत्या मुख्या चर्चा नास्ति। अस्तु, नाम षत्वप्रसङ्गवशात् इदमायातमिति भावः। अस्तु, तत्रापि णिजन्तात् सन्नन्तं दृष्टम्। एवञ्च प्रत्ययमालाप्रकरणं यदग्रे पठिष्यते अस्माभिः आचार्येण तत्प्रकरणस्य अत्र आधारः अपि नाम किञ्चित् निदर्शनम् इव अपि अभूत्। अग्रे अस्माभिः णिन्तात् सन्नन्तात् एवं रीत्या रूपाणि पठनीयानि सन्ति। नाम ण्यन्तात् सन्नन्तं किं रूपं स्यात् एवं रीत्या पठनीयं वर्तते। एकं लघीयः प्रकरणमग्रे पठिष्यते। सम्यक्। ततः अग्रे किं कथयति पश्यामः। ननु त्वचं गृह्णाति त्वचयतीति कथम्। अग्रे कथं वर्तते। न ततः पूर्वमन्यदपि अस्ति खलु। किमस्ति। लोमानि अनुमार्ष्टि अनुलोमयति इति एकमुदाहरणं व्याख्यातरेण चर्चितम्। अस्माभिः तु चर्चनीयं वर्तते। अनुमार्ष्टि नाम तेषाम् उपरि मन्दं मन्दं लोम्नाम् उपरि मन्दं मन्दं हस्तचालनं करोति इति भावः। प्रकृते तदेव अनुलोमन् इत्यस्मात् णिचि नाम द्वितीयान्तात् णिचि सुब्लुकादिकं कृत्वा अनुलोमन् इ टिलोपः भवति। अनुलोम इ अनुलोमि इति ण्यन्तः धातुः अत्र सिद्धो भवति। ण्यन्तः नाम धातुः सिद्धो भवति। तत्र लटि परस्मैपदपक्षे अनुलोमयति अनुलोमयतः अनुलोमयन्ति अनुलोमयसि अनुलोमयर्थः अनुलोमयथ अनुलोमयामि अनुलोमयावः अनुलोमयामः। आत्मनेपदपक्षे अनुलोमयते अनुलोमयेते अनुलोमयन्ते अनुलोमयसे अनुलोमयेथे अनुलोमयध्वे अनुलोमये अनुलोमयावहे अनुलोमयामहे। तत्र लिटि तत्रापि क्रीं लिटि परस्मैपदपक्षे अनुलोमयाञ्चकार अनुलोमयाञ्चक्रतुः अनुलोमयाञ्चक्रुः अनुलोमयाञ्चकर्थ अनुलोमयाञ्चक्रतुः अनुलोमयाञ्चक्र अनुलोमयाञ्चकार अनुलोमयाञ्चकर अनुलोमयाञ्चकृव अनुलोमयाञ्चकृम। क्रीं लिटि अनुलोमयाञ्चक्रे नैव भुवि लिटि आदौ अनुलोमयां बभूव अनुलोमयां बभूवतुः अनुलोमयां बभूवुः अनुलोमयां बभूविथ अनुलोमयां बभूवतुः अनुलोमयां बभूव अनुलोमयां बभूव अनुलोमयां बभूविव अनुलोमयां बभूविम। असिलिटि अनुलोमयामास अनुलोमयामासतुः अनुलोमयामासुः अनुलोमयामासिथ अनुलोमयामासथुः अनुलोमयामास अनुलोमयामास अनुलोमयामासिव अनुलोमयामासिम। ततः अग्रे आत्मनेपदपक्षे अनुलोमयाञ्चक्रे अनुलोमयाञ्चक्राते अनुलोमयाञ्चक्रिरे अनुलोमयाञ्चक्रिषे अनुलोमयाञ्चक्राथे अनुलोमयाञ्चक्रिड्वे अनुलोमयाञ्चक्रे अनुलोमयाञ्चक्रिवहे अनुलोमयाञ्चक्रिमहे। ततः लुटि
अनुलोमयिता अनुलोमयितारो अनुलोमयितारः अनुलोमयितासि अनुलोमयितास्थः अनुलोमयितास्थः अनुलोमयितासि एवम् अनुलोमयितास्मि अनुलोमयितास्वः अनुलोमयितास्मः आत्मनेपदपक्षे अनुलोमयिता अनुलोमयितारौ अनुलोमयितारः अनुलोमयितासे अनुलोमयितासाथे अनुलोमयिताद्धे अनुलोमयिताहे अनुलोमयितास्वहे अनुलोमयितास्महे लृटिपरस्मैपदपक्षे अनुलोमयिष्यति अनुलोमयिष्यतः अनुलोमयिष्यन्ति अनुलोमयिष्यसि अनुलोमयिष्यत्थः अनुलोमयिष्यथ अनुलोमयिष्यामि अनुलोमयिष्यावः अनुलोमयिष्यामः आत्मनेपदपक्षे अनुलोमयिष्यते अनुलोमयिष्येते अनुलोमयिष्यन्ते अनुलोमयिष्यसे अनुलोमयिष्येथे अनुलोमयिष्यध्वे अनुलोमयिष्ये अनुलोमयिष्यावहे अनुलोमयिष्यामहे ततः लोटिपरस्मैपदपक्षे अनुलोमयतु अनुलोमयतात् अनुलोमयताम् अनुलोमयन्तु अनुलोमय अनुलोमयतात् अनुलोमयतम् अनुलोमयत अनुलोमयानि अनुलोमयाव अनुलोमयाम आत्मनेपदपक्षे अनुलोमयताम् अनुलोमयेताम् अनुलोमयन्ताम् अनुलोमयस्व अनुलोमयेताम् अनुलोमयध्वम् अनुलोमयै अनुलोमयावहै अनुलोमयामहै लङि परस्मैपदपक्षे अन्वलोमयत् अन्वलोमयत् ताम् अन्वलोमयन् अन्वलोमयः अन्वलोमयतम् अन्वलोमयत अन्वलोमयम् अन्वलोमयाव अन्वलोमयाम आत्मनेपदपक्षे अन्वलोमयत अन्वलोमयेताम् अन्वलोमयन्त अन्वलोमयथाः अन्वलोमयेथाम् अन्वलोमयध्वम् अन्वलोमये अन्वलोमयावहि अन्वलोमयामहि विधिनिङि परस्मैपदपक्षे अनुलोमयेत् अनुलोमयेताम् अनुलोमयेयुः अनुलोमयेः अनुलोमयेतम् अनुलोमयेत अनुलोमयेयम् अनुलोमयेव अनुलोमयेम आत्मनेपदपक्षे अनुलोमयेत अनुलोमयेयाताम् अनुलोमयेरन् अनुलोमयेथाः अनुलोमयेयाथाम् अनुलोमयेध्वम् अनुलोमयेय अनुलोमयेवहि अनुलोमयेमहि ततः आशीलिङि परस्मैपदपक्षे अनुलोम्यात् अनुलोम्यास्ताम् अनुलोम्यासुः अनुलोम्याः अनुलोम्यास्तम् अनुलोम्यास्त अनुलोम्यासम् अनुलोम्यास्व अनुलोम्यास्म आत्मनेपदपक्षे अनुलोमयीशीष्ठ अनुलोमयीषीयास्ताम् अनुलोमयीषीरन् अनुलोमयीशीष्ठाः अनुलोमयीषीयास्थाम् अनुलोमयीषीध्वम् अनुलोमयीषीय अनुलोमयीषीवहि अनुलोमयीषीमहि ततः तत्र लुङि परस्मैपदपक्षे अन्वलुलोमत् अन्वलुलोमताम् अन्वलुलोमन् अन्वलुलोमः अन्वलुलोमतम् अन्वलुलोमत अन्वलुलोमम् अन्वलुलोमाव अन्वलुलोमाम आत्मनेपदपक्षे अन्वलुलोमत अन्वलुलोमताम् अन्वलुलोमेताम् अन्वलुलोमन्त अन्वलुलोमथाः अन्वलुलोमेथाम् अन्वलुलोमध्वम् अन्वलुलोमे अन्वलुलोमावहि अन्वलुलोमामहि लृङि परस्मैपदपक्षे अन्वलोमयिष्यत् अन्वलोमयिष्येताम् अन्वलोमयिष्यन् अन्वलोमयिष्यः अन्वलोमयिष्येत् नैव पुनः वदामि अन्वलोमयिष्यत् अन्वलोमयिष्यत्ताम् अन्वलोमयिष्यन् अन्वलोमयिष्यः अन्वलोमयिष्यतम् अन्वलोमयिष्यत अन्वलोमयिष्यम् अन्वलोमयिष्याव अन्वलोमयिष्याम आत्मनेपदपक्षे अन्वलोमयिष्यत अन्वलोमयिष्येताम् अन्वलोमयिष्यन्त अन्वलोमयिष्यथाः अन्वलोमयिष्येथाम् अन्वलोमयिष्यध्वम् अन्वलोमयिष्ये अन्वलोमयिष्यावहि अन्वलोमयिष्यामहि इति इमान्यत्र रूपाणि भवन्ति ततः अग्रे इदानीं सत्यापपाशरूपवीणा तूलश्लोकसेना लोम त्वच शब्दः अस्ति खलु अग्रे तत्र कथयति व्याख्याता ननु त्वचं गृह्णाति त्वचयति इति कथं कुतः कथयति त्वच्छब्दात् चकारान्तात् णिचि टिलोपे त्वयतीत्यापत्तेः इत्यत आह त्वचेति मूले त्वचसंवर्णे घः कथयति त्वचसंवर्णे इत्यस्मात् पुंसि संज्ञायां घः प्रायेण इति घः प्रत्ययः त्वचं गृह्णाति त्वचयति एवं खलु नाम घः प्रत्ययः भवति घः प्रत्यये सति घान्तः प्रकृते त्वचा इति शब्दः साध्यते इति
पुंसि संज्ञायां घः प्रायेण इति। ततः तादृशत्वचं गृह्णाति इति। अकारान्तता अत्र आदौ सम्पाद्यते, तत्र कृदन्तस्य घप्रत्ययस्य द्वारा। तदनन्तरं घान्तता अस्य साध्यते, अकारान्तता अस्य शब्दस्य साध्यते। ततः सत्यावकाश इत्यनेन त्वचं गृह्णाति इत्यस्मिन् णिचि त्वचि इति धातुः सिद्धः भवति। एवं खलु। अतः त्वयति इति न भवति, त्वचि त्वचयति, नाम त्वचि इति धातोः त्वचयति इत्यादीनि रूपाणि भवन्ति इति भावः। रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे त्वचयति त्वचयतः, त्वचयन्ति त्वचयसि, त्वचयथः त्वचयथः, त्वचयामि त्वचयावः त्वचयामः। आत्मनेपदपक्षे त्वचयते त्वचयेते त्वचयन्ते त्वचयसे त्वचयेथे त्वचयद्भे त्वचये त्वचयावहे त्वचयामहे। लिटि परस्मैपदपक्षे त्वचयाञ्चकार त्वचयाञ्चक्रतुः त्वचयाञ्चक्रुः त्वचयाञ्चकर्थ त्वचयाञ्चक्रथुः त्वचयाञ्चक्र त्वचयाञ्चकार त्वचयाञ्चकर त्वचयाञ्चकृव त्वचयाञ्चकृम। भूरिटि त्वचयां बभूव त्वचयां बभूवतुः त्वचयां बभूवुः त्वचयां बभूविथ त्वचयां बभूवथुः त्वचयां बभूव त्वचयां बभूव त्वचयां बभूविव त्वचयां बभूविम। असिलिटि त्वचयामास त्वचयामासतुः त्वचयामासुः त्वचयामासिथ त्वचयामासतुः त्वचयामास त्वचयामास त्वचयामासिव त्वचयामासिम। आत्मनेपदपक्षे त्वचयाञ्चक्रे त्वचयाञ्चक्राते त्वचयाञ्चक्रिरे त्वचयाञ्चक्रिषे त्वचयाञ्चक्राथे त्वचयाञ्चक्रिड्ढे त्वचयाञ्चक्रे त्वचयाञ्चक्रुवहे त्वचयाञ्चक्रिमहे। भूरिटि त्वचयां बभूव त्वचयां बभूवतुः त्वचयां बभूवुः त्वचयां बभूविथ त्वचयां बभूवथुः त्वचयां बभूव त्वचयां बभूव त्वचयां बभूविव त्वचयां। क्षन्तव्यः, भुवि असि तु पूर्वदेव भवन्ति रूपाणि। अस्तु। लुटि परस्मैपदपक्षे त्वचयिता त्वचयितारौ त्वचयितारः त्वचयितासि त्वचयितास्थः त्वचयितास्थः त्वचयितास्मि त्वचयितास्वः त्वचयितास्मः। आत्मनेपदपक्षे त्वचयिता त्वचयितारौ त्वचयितारः त्वचयितासे त्वचयितासाथे त्वचयिताद्भे त्वचयिताहे त्वचयितास्वहे त्वचयितास्महे। सम्यक्। तत्र लृटि परस्मैपदपक्षे त्वचयिष्यति त्वचयिष्यतः त्वचयिष्यन्ति त्वचयिष्यसि त्वचयिष्यथः त्वचयिष्यथ त्वचयिष्यामि त्वचयिष्यावः त्वचयिष्यामः। आत्मनेपदपक्षे त्वचयिष्यते त्वचयिष्येते त्वचयिष्यन्ते त्वचयिष्यसे त्वचयिष्येथे त्वचयिष्यद्भे त्वचयिष्ये त्वचयिष्यावहे त्वचयिष्यामहे। लोटि परस्मैपदपक्षे त्वचयतु त्वचयतात् त्वचयतां त्वचयन्तु त्वचय त्वचयतात् त्वचयतं त्वचयत त्वचयानि त्वचयाव त्वचयाम। आत्मनेपदपक्षे त्वचयतां त्वचयेतां त्वचयन्तां त्वचयस्व त्वचयेथां त्वचयध्वं त्वचयै त्वचयावहै त्वचयामहै। लङि परस्मैपदपक्षे अत्वचयत् अत्वचयताम् अत्वचयन् अत्वचयः अत्वचयतम् अत्वचयत अत्वचयम् अत्वचयाव अत्वचयाम। आत्मनेपदपक्षे अत्वचयत अत्वचयेताम् अत्वचयन्त अत्वचयथाः अत्वचयेथाम् अत्वचयध्वम् अत्वचये अत्वचयावहि अत्वचयामहि। विद्रिः परस्मैपदपक्षे त्वचयेत् त्वचयेतां त्वचयेयुः त्वचयेः त्वचयेतं त्वचयेत त्वचयेयं त्वचयेव त्वचयेम। आत्मनेपदपक्षे त्वचयेत त्वचयेयातां त्वचयेरन् त्वचयेथाः त्वचयेयाथां त्वचयेध्वं त्वचयेय त्वचयेवहि त्वचयेमहि। आश्रयलिङ्गे परस्मैपदपक्षे त्वच्यात् त्वच्यास्तां त्वच्यासुः त्वच्याः त्वच्यास्तं त्वच्यास्त त्वच्यासं त्वच्यास्व त्वच्यास्म। आत्मनेपदपक्षे त्वचयिषीष्ट त्वचयिषीयास्तां त्वचयिषीरन् त्वचयिषीष्ठाः त्वचयिषीयास्थां त्वचयिषीढ्वं त्वचयिषीय त्वचयिषीवहि त्वचयिषीमहि। लङि परस्मैपदपक्षे अतत्त्वचत् अतत्त्वचेताम् अतत्त्वचन् अतत्त्वचत् पुनः वदामि अतत्त्वचत् अतत्त्वचताम् अतत्त्वचन् अतत्त्वचः अतत्त्वचतम् अतत्त्वचत अतत्त्वचम् अतत्त्वचाव अतत्त्वचाम। आत्मनेपदपक्षे अतत्त्वचत अतत्त्वचेताम् अतत्त्वचन्त अतत्त्वचथाः अतत्त्वचेथाम् अतत्त्वचध्वम् अतत्त्वचे अतत्त्वचावहि अतत्त्वचामहि। लृङि परस्मैपदपक्षे अतत्त्वचयिष्यत् अतत्त्वचयिष्यताम् अतत्त्वचयिष्यन् अतत्त्वचयिष्यः अतत्त्वचयिष्यतम् अतत्त्वचयिष्यत अतत्त्वचयिष्यम् अतत्त्वचयिष्याव अतत्त्वचयिष्याम। आत्मनेपदपक्षे क्षन्तव्यः
पुनः वदामि लृङि परस्मैपदपक्षे अत्वचयिष्यत् अत्वचयिष्यताम् अत्वचयिष्यन् अत्वचयिष्यः अत्वचयिष्यतम् अत्वचयिष्यत अत्वचयिष्यम् अत्वचयिष्याव अत्वचयिष्यम आत्मनेपदपक्षे अत्वचयिष्यत अत्वचयिष्येताम् अत्वचयिष्यन्त अत्वचयिष्यथाः अत्वचयिष्येथाम् अत्वचयिष्यध्वम् अत्वचयिष्ये अत्वचयिष्यावहि अत्वचयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे सत्यावपाशरूपवीणातूलश्लोकसेनालोमत्वच वर्मशब्दः वर्तते। वर्मणा सन्नह्यति संवर्मयति इति वर्तते मूले प्रदत्तं। तत्र वर्म इति शब्दः चर्मार्थे अपि प्रयुज्यते। व्याख्यात्रा तु अत्र न किमपि उक्तं। वर्मणा सन्नह्यति नाम संवेष्टयति इति तादृशः कश्चन अर्थः। अस्तु, अत्र संवर्मन् इति भवति टिलोपादिकं कृत्वा ण्यन्तः संवर्मि इति धातुः जायते। अस्य लटि परस्मैपदपक्षे संवर्मयति संवर्मयतः संवर्मयन्ति संवर्मयसि संवर्मयथः संवर्मयथ संवर्मयामि संवर्मयावः संवर्मयामः आत्मनेपदपक्षे संवर्मयते संवर्मयेते संवर्मयन्ते संवर्मयसे संवर्मयेथे संवर्मयध्वे संवर्मये संवर्मयावहे संवर्मयामहे। ततः लिटि तत्रापि क्रीलिटि संवर्मयाञ्चकार संवर्मयाञ्चक्रतुः संवर्मयाञ्चक्रुः संवर्मयाञ्चकर्थ संवर्मयाञ्चक्रतुः संवर्मयाञ्चक्र संवर्मयाञ्चकार संवर्मयाञ्चकर संवर्मयाञ्चकृव संवर्मयाञ्चकृम। ततः भुविलिटि संवर्मयां बभूव संवर्मयां बभूवतुः संवर्मयां बभूवुः संवर्मयां बभूविथ संवर्मयां बभूवथुः संवर्मयां बभूव संवर्मयां बभूव संवर्मयां बभूविव संवर्मयां बभूविम। असिलिटि संवर्मयामास संवर्मयामासतुः संवर्मयामास संवर्मयामासिथ संवर्मयामासतु संवर्मयामास संवर्मयामास संवर्मयामासिव संवर्मयामासिम। समीचीनम्। ततः क्रीडिटि संवर्मयाञ्चक्रे संवर्मयाञ्चक्राते संवर्मयाञ्चक्रिरे संवर्मयाञ्चकृषे संवर्मयाञ्चक्राथे संवर्मयाञ्चकृड्भे संवर्मयाञ्चक्रे संवर्मयाञ्चकृवहे संवर्मयाञ्चकृमहे। समीचीनं। ततः अग्रे लुटि तत्रापि परस्मैपदपक्षे संवर्मयिता संवर्मयितारौ संवर्मयितारः संवर्मयितासि संवर्मयितास्थः संवर्मयितास्थ संवर्मयितास्मि संवर्मयितास्वः संवर्मयितास्मः। आत्मनेपदपक्षे संवर्मयिता संवर्मयितारौ संवर्मयितारः संवर्मयितासे संवर्मयितासाथे संवर्मयिताध्वे संवर्मयिताहे संवर्मयितास्वहे संवर्मयितास्महे। लृटि परस्मैपदपक्षे संवर्मयिष्यति संवर्मयिष्यतः संवर्मयिष्यन्ति संवर्मयिष्यसि संवर्मयिष्यथः संवर्मयिष्यथ संवर्मयिष्यामि संवर्मयिष्यावः संवर्मयिष्यामः। आत्मनेपदपक्षे संवर्मयिष्यते संवर्मयिष्येते संवर्मयिष्यन्ते संवर्मयिष्यसे संवर्मयिष्येथे संवर्मयिष्यध्वे संवर्मयिष्ये संवर्मयिष्यावहे संवर्मयिष्यामहे। लोटि परस्मैपदपक्षे संवर्मयतु संवर्मयतात् संवर्मयतां संवर्मयन्तु संवर्मयत्तात् संवर्मयतं संवर्मयत संवर्मयाणि संवर्मयाव संवर्मयाम। एवं खलु। ततः आत्मनेपदपक्षे संवर्मयतां संवर्मयेतां संवर्मयन्तां संवर्मयस्व संवर्मयेथां संवर्मयध्वं संवर्मयै संवर्मयावहै संवर्मयामहै। लङि परस्मैपदपक्षे समवर्मयत्
समवर्मयतां समवर्मयन् समवर्मयः समवर्मयतं समवर्मयत समवर्मयत् नैव समवर्मयं समवर्मयाव समवर्मयाम आत्मनेपदपक्षे समवर्मयत समवर्मयेतां समवर्मयन्त समवर्मयथाः समवर्मयेथां समवर्मयध्वं समवर्मये समवर्मयावहि समवर्मयामहि। ततः लङि आत्मनेपदे मध्यमपुरुषस्य एकवचने समवर्मयथाः इति खलु एवमस्तु। इदानीं विधिलिङि परस्मैपदपक्षे संवर्मयेत् संवर्मयेतां संवर्मयेयुः संवर्मयेः संवर्मयेतं संवर्मयेत संवर्मयेयं संवर्मयेव संवर्मयेम। ततः परस्मै आत्मनेपदपक्षे संवर्मयेत संवर्मयेयातां संवर्मयेरन् संवर्मयेथाः संवर्मयेयाथां संवर्मयेध्वं संवर्मयेय संवर्मयेवहि संवर्मयेमहि। ततः आशीलिङि परस्मैपदपक्षे संवर्म्यात् संवर्म्यास्तां संवर्म्यास्सुः संवर्म्याः संवर्म्यास्तं संवर्म्यास्त संवर्म्यासं संवर्म्यास्व संवर्म्यास्म। आत्मनेपदपक्षे संवर्मयीषीष्ट संवर्मयीषीयास्तां संवर्मयीषीरन् संवर्मयीषीष्ठाः संवर्मयीषीयास्तां संवर्मयीषीढ्वं संवर्मयीषीय संवर्मयीषीवहि संवर्मयीषीमहि। ततः लुङि परस्मैपदपक्षे समववर्मत् समववर्मत् समववर्मतां समववर्मन् समववर्मत् समववर्मः समववर्मतं समववर्मत समववर्मं समववर्माव समववर्माम। सम्यक्। ततः आत्मनेपदपक्षे समववर्मत समववर्मेतां समववर्मन्त समववर्मथाः समववर्मेथां समववर्मध्वं समववर्मे समववर्मावहि समववर्मामहि। ततः लृङः परस्मैपदपक्षे समवर्मयिष्यत् समवर्मयिष्यतां समवर्मयिष्यन्। ततः मध्यमपुरुषे समवर्मयिष्यः समवर्मयिष्यतं समवर्मयिष्यत समवर्मयिष्यं समवर्मयिष्याव समवर्मयिष्याम। आत्मनेपदपक्षे समवर्मयिष्यत समवर्मयिष्येतां समवर्मयिष्यन्त समवर्मयिष्यथाः समवर्मयिष्येथां समवर्मयिष्यध्वं समवर्मयिष्ये समवर्मयिष्यावहि समवर्मयिष्यामहि। समीचीनम्। अग्रे सत्यावकाशरूपमेण तूलश्लोकसेन लोमत्वच वर्ण इति शब्दः वर्तते। तत्र कथयति मूले वर्णं गृह्णाति वर्णयति एवं खलु। अत्र ण्यन्तः वर्णि इति धातुः जायते। अस्य लटि परस्मैपदपक्षे वर्णयति वर्णयतः वर्णयन्ति वर्णयसि वर्णयथः वर्णयथ वर्णयामि वर्णयावः वर्णयामः। आत्मनेपदपक्षे वर्णयते वर्णयेते वर्णयन्ते वर्णयसे वर्णयेथे वर्णयध्वे वर्णये वर्णयावहे वर्णयामहे। ततः लिटि परस्मैपदपक्षे तत्र वर्णयाञ्चकार वर्णयाञ्चक्रतुः वर्णयाञ्चक्रुः वर्णयाञ्चक्रथ वर्णयाञ्चक्रतुः वर्णयाञ्चक्र वर्णयाञ्चकार वर्णयाञ्चक्र वर्णयाञ्चकृव वर्णयाञ्चकृम। भुविलिटि वर्णयां बभूव वर्णयां बभूवतुः वर्णयां बभूवुः वर्णयां बभूविथ वर्णयां बभूवथुः वर्णयां बभूव वर्णयां बभूव वर्णयां बभूविव वर्णयां बभूविम। असिलिटि वर्णयामास वर्णयामासतुः वर्णयामासुः वर्णयामासिथ वर्णयामासतुः वर्णयामास वर्णयामास वर्णयामासिव वर्णयामासिम। आत्मनेपदपक्षे वर्णयाञ्चक्रे वर्णयाञ्चक्राते वर्णयाञ्चक्रिरे वर्णयाञ्चकृषे वर्णयाञ्चक्राथे वर्णयाञ्चकृड्वे वर्णयाञ्चक्रे वर्णयाञ्चकृवहे वर्णयाञ्चकृमहे इति इमानि लिटि रूपाणि भवन्ति। तत्र लुटः आरभ्य रूपाणि वयम् अग्रिमे पाठे पठिष्यामः।
अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे तिङन्ते नामधातुप्रकरणस्यास्य 18 पाठ एष सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः वह्भ्यः।